श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रम्। ओं श्रीदेव्युवाच देवदेव महादेव त्रिकालग्नमहेश्वर करुणाकर देवेश भक्तानुग्रहकारका अष्टोत्तरं शतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। श्रीईश्वरोवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणात् भक्तिमुक्तिदं राजवस्यकरं दिव्यां गुह्यात् गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्पष्टिकलास्पदं पद्मादीनां वरन्तानां निधीनां नित्यदायकं समस्तदेव संसेवा मणिमा दुष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्या वक्ष्यामि समाहितमनः शृणुः। अस्य श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य महालक्ष्मीस्तु देवता क्लीं बीजं भुवनेश्वरी शक्तिः श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थजपे विनियोगः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अवप्रदं मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः सदां शक्तिभिः सरसिजनयने सरोजहस्ते दौलतराङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामाक्षी क्रोधसम्भवाम् अनुग्रहवरदां बुद्धिं अनगां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षी पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवी पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रमां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं बिल्वनिलयां वरारोहां यशस्विनी वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रवणसौम्यं शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मी वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवी विष्णुवक्ष स्थलस्थितां विष्णुपत्नी प्रसन्नाक्षी नारायण समाश्रितां दारिद्र्यध्वंसिनीं देवी सर्वोपद्रववारिणीं नवदुर्गां महङ्काली ब्रह्म विष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धव्यभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसि